चिक्री चक्रारपङ्क्तिं हरिरपि च हरिं दूर्झटि दूर्ध्वजान्ता नक्षं नक्षत्रनाथोरुणमभिवरुणः कुबराग्रं कुबेरः ब्रह्म सङ्घः सुराणां जगदुपकृतये नित्ययुक्तस्य यस्य स्तौति प्रीतिप्रसन्नो वह महिमरुचे सोवतस्यन्दनो सो सोवतास्यन्दनो वः नेत्राहीनेन मूले विहितपरिकरः सिद्धसा चैर्मरुद्भिः पादोपान्ते स्तु तूलं बलिहरिरभसा कर्षणाद्बद्धवेगः भ्राम्यन् व्यो माम्बुराशावशिशिरकिरणस्यन्दनसन्ततं वो महिमे वा परो मन्दराद्रिः मण्डलवर्णनम् यज्वायोभिज महानाम पाहताति मेरम चक्षुषाम अन्जनम् या यज्वारम् यन्न लुक्ति भाजाम यदा किल भोवन ज्योतिषामेकमोऽह कहा यद्रुष्चम भोनिधानाम धारणीरथा धारणीरथसुधापानापात्रम् महजद्दिश्यादीसस्य भाषाम वहा प्रेलावधिष्णुसिन्धोपयिवखमिवर्धोद्ग्रहोद्गद्गताग्रग्रहोढुस्तोको भिन्नस्वचिह्नप्रसवमिव मधो रास्यमस्यन्मनांसि प्रातः प्रष्णोऽसुभानि प्रशमयतु शिरः शेखरीभूतमद्रे पौरस्य स्तोगभस्तिभिस्तिमितमस् తమ తమ ఖం మండలం వహ ప్రత్యుప్తస్తప్ప్త హేమోజల పద్మరాగేణకింజల్ కపుంజోయిలసిరంబరేవరస్ కాళవ్యాళస్ మహితమోహో మూర్ధ్ రనం మహజ్జ తీర్థా సోత్రమండలం మండలం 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 వహ

यत्प्राच्याम प्राचकास्ति प्रभावति च यत प्राच्यसा प्राच्य उज्जिहाना दिद्धं मध्ये यदहनो भवति तत रुचायान चोत्त्वाज्यते हह यत् पर्यायेण लोकान् प्रतापति च जगतां जीवितं यच्चत द्वो विस्वानुग्राहि विश्वं सृजित पिचरवेर मंडल रवेर मंडलं मुक्तयेस्तु శుచ్యంతూఢానుకారాకర వసతీ స్థలీనాప్త స్ఫుటంతోయుం ఛండా సోరకాండత్రిభువనదహనాశంకయృత్స్ సంహాలోత్రం ప్రధాన్ బుదే మండలం వహ पङ्कपूरं उद्योद्यानवाप्यां बहुलतमरुणच्छायया विस्फुरन्त्या कल्याणानि क्रियाद्वहकमलमिव वहन्मण्डलं चण्डभानोरन्वितं तृप्तिहेरो रसकृदळिकुलाकारिणा राहुणायत् चक्षुर्दक्षद्विषो यन्न तु दहति परं पूरयत्येव कामम् नास्तं जुष्टं मरुद्भिव्यदिह नियमिनां ज्ञानपात्रं भावाब्धौ यद् ज्ञानपात्रं भावाब्धौ यद्वीतश्रान्ति शश्वभ्रमदभिजगतां भ्रान्तिमभ्रान्ति हन्ति तन्मण्डलं वहा